आदित्य हृदय स्तोत्र एक पवित्र वैदिक स्तोत्र है जो भगवान सूर्य देव की महिमा का गान करता है। यह स्तोत्र वाल्मीकि रामायण के युद्धकांड में वर्णित है। इसे स्वयं महर्षि अगस्त्य ने भगवान राम को युद्ध के दौरान ऊर्जा, साहस और विजय प्राप्त करने के उद्देश्य से सुनाया था। यह स्तोत्र सूर्य उपासना का एक अति महत्वपूर्ण ग्रंथ है जो व्यक्ति को मानसिक और शारीरिक बल प्रदान करता है। आदित्य हृदय स्तोत्र की पृष्ठभूमि। वाल्मीकि रामायण के अनुसार जब भगवान राम और रावण के बीच घोर युद्ध चल रहा था, तब राम रावण के युद्ध कौशल और शक्ति से चिंतित हो गए। इस समय महर्षि अगस्त्य प्रकट हुए और उन्होंने राम को सूर्य देव की स्तुति करने के लिए आदित्य हृदय स्तोत्र का उपदेश दिया। अगस्त्य मुनि ने कहा कि यह स्तोत्र भगवान सूर्य, जिन्हें आदित्य भी कहा जाता है, का हृदय है। इसका पाठ करने से सभी भय समाप्त होते हैं, मनोबल बढ़ता है और निश्चित रूप से विजय प्राप्त होती है। आदित्य हृदय स्तोत्र का महत्व। सूर्योपासना का आधार। यह स्तोत्र भगवान सूर्यदेव की महिमा का वर्णन करता है और उनकी कृपा प्राप्त करने का एक श्रेष्ठ साधन है। भय और चिंता का नाश। इसका नियमित पाठ करने से व्यक्ति के मन से भय और चिंता समाप्त होती है। शारीरिक और मानसिक ऊर्जा। आदित्य हृदय स्तोत्र सूर्यदेव की ऊर्जा को आत्मसात करने का माध्यम है, जिससे शरीर और मन सशक्त होते हैं। विजय का सूत्र। युद्ध या किसी भी चुनौती में विजय प्राप्त करने के लिए यह स्तोत्र अत्यंत प्रभावी है। स्वास्थ्य लाभ। सूर्यदेव को आरोग्य और जीवन शक्ति का प्रतीक माना गया है। उनके स्तोत्र का पाठ करने से व्यक्ति दीर्घायु और स्वास्थ्य प्राप्त करता है। आदित्य हृदय स्तोत्र में इसमें भगवान सूर्य की महिमा, शक्ति और उनके गुणों का वर्णन है। कुछ प्रमुख अंश निम्नलिखित है। सूर्य देव की महिमा। जपा कुसुम संकाशम काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। अर्थ, जो भगवान सूर्य लाल कमल के फूल के समान तेजस्वी है, कश्यप मुनि के पुत्र है, महान प्रकाशवान है, अंधकार और पाप का नाश करने वाले हैं, मैं उन दिवाकर को प्रणाम करता हूँ। सूर्य की अनंत शक्ति। आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः। अर्थ, मैं आदित्य, सोम, मंगला, बुध, गुरु, शुक्र, शनि, राहु और केतु को नमस्कार करता हूँ। सूर्य देव के गुणों का वर्णन। सर्वमंगल मांगल्यम सर्व पाप प्रणाशनम चिंता शोक प्रशमनम आयुर्वर्धनमुत्तमम्। अर्थ, भगवान सूर्यदेव सभी मंगल कार्यों के स्रोत, सभी पापों का नाश करने वाले, चिंता और शोक का शमन करने वाले और आयु को बढ़ाने वाले हैं। श्री गणेशाय नमः। हेरम्बासुरपूजितो गुणमयो लम्बोदरा श्रीयुतो श्रीशुण्डो गजकर्णको गजमुखो गम्भीर विद्यो गुणी गौर्जापुत्र गणेश्वरो हरसुतो गोविंद पूजा कृतो यात्रा जन्म विवाह यज्ञ समये कुर्यात् सदा मंगलम्। ध्येयः सदा सवितृमण्डल मध्यवर्ती नारायणः सरसिजासनि सन्नविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरणमय वपुर्धृत शङ्ख चक्रः। श्री आदित्य हृदय स्तोत्रम विनियोगः। ओमस्य आदित्य हृदय स्तोत्र त्यागस ऋषि अनुष्टुप छन्दः। आदित्य हृदय भूतो भगवान ब्रह्मा देवता निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। श्री आदित्य हृदय स्तोत्रम ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याद्गमी राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वान् नरीन् वत्स समरे बीजयिष्यसे। आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमंगलमांगल्यं सर्वपाप प्रणाशनम चिंता शोक प्रशमनम आयुवर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्यस्य तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्थिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो बसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्ण सदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चे सप्त सप्तर्च मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो ह्यस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः घन वृष्टिरपां मित्रो विन्ध्यवीथी प्लवङ्गवः आतपी मण्डली मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते। नमः पूर्वाय गिरे पश्चिमाद्रायाद्रये नमः ज्योतिर्गणानां पते दिनाधिपतये नमः। जयाय जय भद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्त चामीकराभाय हरे विश्वकर्मणे नमस्तमोभिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेव सृजति प्रभु पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। देवाश्च क्रतुवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभु। येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः काश्चिन्नावसीदति राघव। पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्सत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भृत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत्। सर्वयत्नेन महता वृत्तस्तस्य वधे भवत्। अथ रविर्वदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगण मध्यगतो वचस्त्वरेति। जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगस्त्य प्रोक्त आदित्य हृदय स्तोत्रम आदित्यार्पणमस्तु। कृपया हमारे चैनल को लाइक, कमेंट और सब्सक्राइब ज़रूर कर दें। धन्यवाद।